वेलकम टू दैवास् दैवीगम श्री श्रीमते रामानुजाय नमः श्रीमते महादेशिकाय नमः श्री श्रीमान वेंकटनाथार्य श्रीमान् वेङ्कटनातार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदाहृदि मानातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षःपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये आविर्भावः कलशजलदा वध्वरेवापि यस्याः स्थानं यस्या सरसि झवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामेव त्वाम् अनितरगतिस् स्तोतुमाशंसमानः सिद्धारम्भः सकलभुवन श्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसेकस्य न स्यात् यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्तेमप्रलय रचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिना मेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्गं नित्प्रत्यूहप्रणयघटितं देवि नित्यान्नपायं विष्णुस्त्वं चेत्यनवधिगुणम् द्वन्द्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः उद्देशयत्वं जननि भजतोर् उज्झितोपाधिगन्धं प्रत्यग्रूपे कविषि एकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमानः नावच्चेदं भजति महिमा नर्तयन्मानसम्नः पश्यन्ति शुश्रुतिषु परितसूरिबृन्देन सार्धं मध्ये कृत् त्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमयूदवृत्तौ ब्रह्मेशाध्या दधति युवयोर् अक्षसारप्रचारम् अस्येषा ना त्वमसि जगतः संश्रयन्ती मुकुन्दम् लक्ष्मी पद्मा जलदितनया विष्णुपत्नीधिरेति यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तः नावर्तन्ते प्रेरिते जन्मचक्रे त्वामेवाहु कतिचिदपरे त्वत्प्रियं लोकनाथम् किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वं सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचक्युस्त्वां प्रियसहचरीमैकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः धत्ते शोभां हरिमरकते तावकीमूर्तिराध्या। तन्वीतुङ्गस्तनभरनता तप्तजाम्बूनदाबा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छा वे गोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात्कुसुमधनुषः किंकरो मेरुधन्वा यस्यां नित्यं नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मेतासां परिणतिरसौ भावलेशैस्त्वधियैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषन्नाम् अम्बोराशेरधिगतसुधा संप्लवाधुत्थितां त्वां पुष्पासारस्तगितभुवनैः पुष्कलावर्तकाद्यैः क्लिप्तारम्भाः कनककलशैर् अभ्यषिञ्चन् गजेन्द्राः आलोक्यत्वम् अमृतसहजे विष्णुवक्सस्तलस्ताम् शापाक्रान्दा शरणमगमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्रा सारनीलाम्बुवाहैः अम्बोजानांषसि मिषताम् यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामहमहमिकां तन्वते सम्पदोगाः योगारम्भत्वरितमनसो त्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिहये धारयन्ते धनायां तेषां भूमेर्धनपतिगृहा दम्भराधम्बुधेर्वा धारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनाम् श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसाधारयन्तः छत्रछायासुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदितास्रग्भिणः सञ्चरन्ती ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् धूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् विद्याम् अम्बस्तम्भावधि आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीडं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम् सेवे देवि त्रिदशमहिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नषन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितधयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरि लब्धसब्रह्मचर्यैः घर्मेतापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमनघैर् आर्द्रयेताः कटाक्षैः सम्पद्यन्ते भवभयतमीबाणवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतश् शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्तान् माता देवी त्वमसि भगवान वासुदेव पिता मे जात सोहम जननी युवयो रेकलक्ष्यम धयाया धत्तो युष्मत परिजनतया देशी कैर अप्यतस्त्वं किम्ते भूय प्रिय मिलिकिल स्मेर वक्त्रा विभासी कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद् दिव्यामधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवनप्रार्थनाकामधेनुः कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदानिगमवचसां मौलिमन्दारमाला सम्पद्दिव्या दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थनाकामधेनुः उपचितगुरुभक्तेरुद्धितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां सरसिजनिलया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्ति ै कल्पमानं प्रजानां सरसिजनिलया स्तोत्रमेतत्पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति इति श्रीस्तुतिः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः